श्री गुरुभ्यो नमः हरिः ओम। श्रीमद् भागवतम कैंटो 10 द समम बोनम चैप्टर 18 लॉर्ड बलरामा स्लेस द डीमन प्रलंबा। शुक उवाच अत कृष्ण परिवृतो ज्ञातिर्मुदितात्मभिः अनुगीयमानो न्यविशद् व्रजं गोकुलमण्डितं व्रजे विक्रीडतोर्येवं गोपालच्चद्ममायया ग्रीष्मो नामर्तुरभवन् नातिप्रेयाञ्चरीरिणां स च वृन्दावनगुणैर्वसन्त इव लक्षितः यत्रास्ते भगवान् साक्षाद् रामेण सह केशवः यत्र निर्जरनिर्ह्राद निवृत्तस्वन जिल्लिकम् षष्पत्तच्चीकरर्जीष द्रुममण्डलमण्डितम् सरित्सरप्रस्रवणोर्मिवायुना कह्लारकञ्जोत्पलरेणुहारिणा न विद्यते यत्र वनौकसान्दवो निदागवह्न्यर्कभवो दिशात्मले अगादतो यह्रदिनीतटोर्मिभिर्द्रपत्पुरीष्यापुलिनैः समन्ततः न यत्र चण्डांशुकरा विशोल्बणा भुवोरसंशात्वलितं च गृह्णते वनं कुसुमितं श्रीमन् न दच्चित्रमृगद्विजम् घायन्मयूरभ्रमरम् कूजत्कोकिलसारसम् क्रीडिष्यमाणस्तत्कृष्णो भगवान् फलसंयुतः वेणुं विरणयन् गोपैर्होदनैः संवृतो विशद प्रवालभर्हस्तबक स्रग्धातु कृतभूषणाः रामकृष्णादयो गोपा न नृतुर्युयुधुर्जगुः कृष्णस्य नृत्यत केचिज् जगुकेचिद् अवादयन् वेणुपाणितलैः शृङ्गैः प्रशशंसुरता परे गोपजाति प्रतिच्छन्ना देवा गोपाल रूपिणौ ईढिरे कृष्ण रामौ च नटा इव नटं नृप भ्रमणैर्लङ्घनै क्षेपैर्आस्फोटन विकर्षणैः छिक्रीडतुर्नियुद्धेन काकपक्षतरौ क्वचित् क्वचिन्नृत्यत्सु चान्येषु गायकौ वादकौ स्वयं शशंसतुर्महाराज साधु साद्वितिवादिनौ क्वचित् भिल्वै क्वचित् कुम्भैः वचामलकमुष्टिभिः अस्पृश्य नेत्रबन्धाद्यैः क्वचिन्मृगकगेहया क्वचिच्चद्धर्दुरप्लावैर्विविधैरुपहासकैः कदाचित्स्यन्धोलिकया कर्हिचिन्द्रुपचेष्टया एवं तौ लोकसिद्धाभिः क्रीडाभिश्चेरतुर्वने
नद्यद्रिध्रोणिकुञ्जेषु खाननेषु सरस्तु च पशुंश्चारयतोर्घोपैस्तद्वने रामकृष्णयोः घोपरूपी प्रलम्भोगाद् असुरस्तज्जिहीर्षया तं विद्वान् अपिदाशार्हो भगवान् सर्वदर्शनः अन्वमोदत तत्सख्यं पदं तस्य विचिन्तयन् तत्रोपाहूय गोपालान् कृष्णप्राह विहारविते हे गोपा विहरिष्यामो त्वन्द्वीभूय यतायतम् तत्र चक्रुपरिवृढौ गोपारामजनार्दनौ कृष्णसङ्घट्टिन केचिद् आसन् रामस्य चापरे आछेरुर्विविधा क्रीडा बाह्यवाहकलक्षणाः यत्रारोहन्ति जेतारो वहन्ति च पराजिताः वहन्तो बाह्यमानाश्च चारयन्तश्च गोदनम् पाण्डीरकं नाम वटम् जग्मुकृष्णपुरोगमाः रामसङ्घट्टिनो यर्हि श्रीधामवृषभादयः क्रीडायां जैनस्तांस्तान् ऊहु कृष्णादयो नृप उवाह कृष्णो भगवान् श्रीदामानं पराजितः वृषभं भद्रसेनस्तु प्रलम्बो रोहिणीसुतम् अविषह्यं मन्यमानः कृष्णं दानवपुङ्गवः वहन् द्रुततरं प्रागाद् अवरोहणतत्परम् तमुद्वहन्धरणिधरेन्द्रगौरवम् महासुराविगतरयो निजं वपुः स आस्तितपुरटपरिच्छदो बभौ तडिद्युमान् उडुपतिवाढिवाम्बुदः निरीक्ष्य तद्वपुरलम् अम्बरे चरत् प्रदीप्तदृग्भ्रुकुटितटोग्रधंष्ट्रकम् ज्वलच्छिकं कटककिरीटकुण्डल द्विषाद्भुतं हलदर ईषदत्र सत् अतागतस्मृतिरभयोरिपुं बलो विहाय सार्थम् इव हरन्तमात्मनः रुषाः नच्चिरसि दृढेन मुष्टिना सुरादिपो गिरिम् इव वज्ररंहसा स आहतः सपदि विशीर्णमस्तको मुखाद्वमन्रुधिरमपस्मृधोऽसुरः महारवं व्यसुरपतत्समीरयन् घिर्यता मगवत आयुधाहतः दृष्ट्वा प्रलम्बं निहतं बलेन बलशालिना गोपासु विस्मिता आसन् साधु साद्वितिवादिनः आशिषोऽभिगृणन्तस्तं प्रशशं सुस्तदर्हणम् प्रेत्याघतम् इवालिङ्ग्य प्रेम विह्वलचेतसः पापे प्रलम्बे निहते देवा परमनिर्वृताः अभ्यवर्षन् बलं माल्यैः शशंसु साधु साद्विति हरिः ॐ तत्सत्।